श्रीगुरुभ्यो नमः। सर्वविघ्नप्रशमनं सर्वसिद्धिकरं परं सर्वजीवप्रणेतारं वन्दे विजयदं हरिम्। आस्यतामिति उदीर्य उपविष्टे सत्यवत्याः सुते सत्यवाची मानयन्मन्दहासावलोकैः तान्मुनीन्द्रानिह उपाविशत्सः। कश्यपः सर्वलोकाढ्यः सर्वभूतहिते रतः नराणां पापनाशाय ऋषिरूपेण तिष्ठति। कश्यपः सर्वलोकाढ्यः सर्वभूतहिते रतः नराणां पापनाशाय ऋषिरूपेण तिष्ठति। कश्यपः सर्वलोकाढ्यः सर्वभूतहिते रतः नराणां पापनाशाय रुचिरूपेण तिष्ठति। अत्र ये च नमस्तुभ्यं सर्वभूतहितेषिणे तपोरूपाय सत्याय ब्रह्मणे अमिततेजसे। अत्र ये च नमस्तुभ्यं सर्वभूतहितेषिणे तपोरूपाय सत्याय ब्रह्मणे अमिततेजसे। अत्र ये च नमस्तुभ्यं सर्वभूतहितेषिणे तपोरूपाय सत्याय ब्रह्मणे अमिततेजसे। भारद्वाज नमस्तुभ्यं सदा ध्यानपरायण महाजटिलधर्मात्मन् पापं संहर मे सदा। भारद्वाज नमस्तुभ्यं सदा ध्यानपरायण महाजटिलधर्मात्मन् पापं संहर मे सदा। भारद्वाज नमस्तुभ्यं सदा ध्यानपरायण महाजटिलधर्मात्मन् पापं संहर मे सदा। विश्वामित्र नमस्तुभ्यं ज्वलन्मुखमहाबल प्रत्यक्षीकृतगायत्र तपोरूपेण संस्थितः। विश्वामित्र नमस्तुभ्यं ज्वलन्मुखमहाबल प्रत्यक्षीकृतगायत्र तपोरूपेण संस्थितः। विश्वामित्र नमस्तुभ्यं ज्वलन्मुखमहाबल प्रत्यक्षीकृतगायत्र तपोरूपेण संस्थितः। हिरण्यगर्भसम्भूतं जटामुकुटधारिणं कुमुद्वतीपतिं शान्तौ विश्वामित्रमहं भजे। हिरण्यगर्भसम्भूतं जटामुकुटधारिणं कुमुद्वतीपतिं शान्तौ विश्वामित्रमहं भजे। हिरण्यगर्भसम्भूतं जटामुकुटधारिणं कुमुद्वतीपतिं शान्तौ विश्वामित्रमहं भजे। गौतमः सर्वलोकानां ऋषीणां च सदा प्रियः श्रौतानां कर्मणां चैव सम्प्रदायप्रवर्तकः। गौतमः सर्वलोकानां ऋषीणां च सदा प्रियः श्रौतानां कर्मणां चैव सम्प्रदायप्रवर्तकः। गौतमः सर्वलोकानां ऋषीणां च सदा प्रियः श्रौतानां कर्मणां चैव सम्प्रदायप्रवर्तकः। शान्तं जितारिषड्वर्गं भृगुपुत्रं महाद्युतिं दण्डाक्षसूत्रपाणिं च जमदग्निं नमाम्यहं। शान्तं जितारिं षड्वर्गं भृगुपुत्रं महाद्युतिं दण्डाक्षसूत्रपाणिं च जमदग्निं नमाम्यहं। शान्तं जितारि षड्वर्गं भृगुपुत्रं महाद्युतिं दण्डाक्षसूत्रपाणिं च जमदग्निं नमाम्यहं। जमदग्निर्महातेजाः तपसा कल्पितं धनं लोकेषु धर्मसिद्ध्यर्थं सर्वपापन्निवर्तय। जमदग्निर्महातेजाः तपसा कल्पितं धनं लोकेषु धर्मसिद्ध्यर्थं सर्वपापन्निवर्तय। जमदग्निर्महातेजाः तपसा कल्पितं धनं लोकेषु धर्मसिद्ध्यर्थं सर्वपापन्निवर्तय। तपोनिधिं दया सिन्धुं ब्राह्मणं ब्रह्मसम्भवं स्रग्गन्धपाणिं वरदं वसिष्ठं प्रणमाम्यहं। तपोनिधिं दया सिन्धुं ब्राह्मणं ब्रह्मसम्भवं स्रग्गन्धपाणिं वरदं वसिष्ठं प्रणमाम्यहं। तपोनिधिं दया सिन्धुं ब्राह्मणं ब्रह्मसम्भवं सग्रन्थपाणिं वरदं वसिष्ठं प्रणमाम्यहं। नमस्तुभ्यं वसिष्ठाय जटिलाय महात्मने धर्मरूपाय सत्याय लोकानां हितकारिणे। नमस्तुभ्यं वसिष्ठाय जटिलाय महात्मने धर्मरूपाय सत्याय लोकानां हितकारिणे। नमस्तुभ्यं वसिष्ठाय जटिलाय महात्मने धर्मरूपाय सत्याय
लोकानां हितकारिणे अरुन्धती नमस्तुभ्यं महाधर्मप्रवर्धिनि पतिव्रतानां सर्वासां धर्मशीलप्रवर्तिके अरुन्धती नमस्तुभ्यं महाधर्मप्रवर्धिनि पतिव्रतानां सर्वासां धर्मशीलप्रवर्तिके अरुन्धती नमस्तुभ्यं महाधर्मप्रवर्धिनि पतिव्रतानां सर्वासां धर्मशीलप्रवर्तिके वेदवेदाङ्गतत्त्वज्ञौ सूर्याराधनतत्परं धर्ममार्गप्रदातारं नमामि गुरुमुत्तमं वेदवेदाङ्गतत्त्वज्ञौ सूर्याराधनतत्परं धर्ममार्गप्रदातारं नमामि गुरुमुत्तमं वेदवेदाङ्गतत्त्वज्ञौ सूर्याराधनतत्परं धर्ममार्गप्रदातारं नमामि गुरुमुत्तमम् अगस्त्यं कुम्भसम्भवं त्रिकालज्ञानिनं प्रभुं दक्षिणदिशावासिनं ज्ञानानन्दं नमाम्यहम् अगस्त्यं कुम्भसम्भवं त्रिकालज्ञानिनं प्रभुं दक्षिणदिशावासिनं ज्ञानानन्दं नमाम्यहम् अगस्त्यं कुम्भसम्भवं त्रिकालज्ञानिनं प्रभुं दक्षिणदिशावासिनं ज्ञानानन्दं नमाम्यहम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् मुख्यप्राणेन मद्देहे मन्त्रत्रयजपः सदा अनुग्रहाय मे विष्णुर्प्रीतये क्रियते हि सः एकविंशतिसहस्रात्मा सषट्शतमहर्निशं तत्सर्वं विष्णुपूजास्तु प्रीयतां प्राणमापतिः प्रीयतां प्राणमापतिः प्रीयतां प्राणमापतिः मासनियामक श्रीपुरुषोत्तमः प्रीयतां श्रीकृष्णार्पणमस्तु।